श्री आदित्यस्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची
देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजो निधिहरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजो निधिहरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजो निधिहरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता
वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगोरविः भगस्तवष्टायर्माहंसो हेलिस्तेजोनिधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे
नमामि शृणुभास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगो रविः भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशै राजेन्द्रे नमामि शृणुभास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रगो रविः भगस्तवष्टायर्माहंसो हेलिस्तेजो निधि हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः विवस्वानादिदेवश्ची देवदेवो दिवाकरः धन्वन्तरी व्याधिहर्ता ददुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सुष्मात्मा सर्वतोमुखः श्री आदित्यस्तोत्रम् सम्पूर्णम्।